नमस्कार दोस्तों, आज बुधवार मकर संक्रांति। आज का दिन विशेष है क्योंकि गणेश जी के आशीर्वाद से आपका जीवन में नई शुरुआत होगी। आज श्रवण करें इस गणेश मंत्र को। हर शब्द में गणेश जी आपका धन संबंधित परेशानी दूर करेंगे। याद रखें, बुधवार मकर संक्रांति के दिन गणेश जी का आशीर्वाद विशेष होता है। बस 108 बार इस मंत्र पर ध्यान दें और आप देखने लगेंगे कैसे आपके जीवन में नई संभावनाएं और धन लाभ आते हैं। वीडियो को लाइक करें, शेयर करें और सब्सक्राइब करें ताकि और ऐसे रहस्यमय मंत्र वीडियोस आप तक पहुंचे। तो फिर आइए दोस्तों, श्रवण करते हैं गणेश जी के उस मंत्र को। एकदन्तं महाकायं लंबोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। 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 एकदन्तं महाकायं लंबोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्।
एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं
लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं
विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं
विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरं देवं हिरम्बं प्रणमाम्यहम्।